मम नाम गणेशतिम्मण्णभट्टः। अहं तिरुपतिस्थ राष्ट्रीयसंस्कृतविश्वविद्यालये शिक्षाशास्त्रविभागे शोधच्छात्रः अस्मि। अस्माकं IKS परियोजनायाः इंटर्नशिप् मध्ये वेदेषु शास्त्रेषु च भारतीयज्ञानपरम्परा इति प्रमुखः विषयः आसीत्। तदन्तर्गतत्वेन भारतीयमनोविज्ञानं, बुद्धिः, तत्स्वरूपं, व्यक्तित्वं, मानसिकस्तराः, पितृपालनं, बालेषु तत्प्रभावः, मार्गदर्शनं, परामर्शश्च इत्यादयः उपविषयाः आसन्। एतेषु विषयेषु अस्माभिः 5 शोधपत्राणि लेखनीयानि आसन्। अस्माकं मार्गदर्शकरूपेण शिवरामभट्टवर्याः, सीतारामशर्ममहोदयाः, दत्तात्रेयशर्ममहोदयाः आसन्। ते अस्माकं कृते मार्गदर्शनं प्रदत्तवन्तः। एतादृशीनां परियोजनानां कारणेन वेदेषु, शास्त्रेषु, प्राचीनग्रन्थेषु च विद्यमानां वैज्ञानिकतां सामान्यजनाः अपि अवगन्तुं शक्नुवन्ति। अनया परियोजनया एवं इंटर्नशिप् इत्यनेन अस्माभिरपि केचन नूतनविषयाः अवगताः, वयं लाभान्विताः इत्यतः अस्य परियोजकेभ्यः, मार्गदर्शकेभ्यश्च मम कार्तज्ञं विनिवेदयामि। धन्यवादाः।